Start. Start Chema. Hi, my name is Samanvita. Today I will be reciting 17th chapter. Mother name, father name, tell me your teacher name. My mother's name is Gayatri. My father's name is Mallikarjuna. My teacher name is Sudhavani ma'am. Om Shri Paramatmane Namaha. अथ सप्तदशोऽध्यायः शतात्रयविभागयोगः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमहो रजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धमयोऽयं पुरुषः यो यच्छ्रद्धश्च एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांशान्ये यजन्ते तामसज्जनाः शास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवन्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुसत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्या स्निग्धा शिरा हृद्याः आहार सात्विकप्रियाः कट्वं ललवनातीक्ष्णरुक्षाविदाहिनः आहार राजसस्यस्तः दुःखशोकमयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अपलक्काङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यस्तव्यमेवेति मनः समाधाय स सात्विकः अभिसन्ताय तु फलं दम्भर्थमपि चेवयत् युज्यते भरतश्रेष्ठ तयज्ञं विद्धि राजसं विधिहीनमशुष्टानां मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं चौजमार्जवं ब्रह्मचर्यामहिंसा च शारीरं तप उच्यते अनुद्वेगं करं वाक्यं सत्यं प्रियहितं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलक्काङ्क्षिभिर्युक्तैः सात्विकं परिचक्ष्यते सत्कारमानपूजार्थं तपोदम्भेन चेवयत् तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्रहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते चापरिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं राजसं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदा यज्ञाश्च विहिताः पुरा
तस्मदोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं सततं ब्रह्मवादिनां तदिद्यनभिसन्ताय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सतित्येतत् युज्यते प्रशिष्टे कर्मणि तथा शसप्तः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सतीति चोच्यते कर्म चैव ततर्तीयं सतीत्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तत्तं कृतं च यत् असतीत्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः బాగా చెప్పాను నాన్న సమన్విత, బాగా చెప్పావు. కానీ 17లో అఫలాకాంక్షి బిర్యుక్తై అది ఓకే, బిర్యుక్త అన్నట్టు అన్నావు. మళ్ళీ 24 శ్లోకంలో తస్మాదో తస్మదో అని మిత్యుదాహృత్య అదొకటి చిన్న, ఆ రెండు చిన్న కరెక్షన్స్ ఓకేనా, ఆ రెండు కరెక్ట్ చూసుకో. అదర్వైజ్ చాలా బాగా చెప్పావు, దానికి ఫినిష్ చేసేసా. థ్యాంక్ యూ ఆంటీ.